विराजो अधिपूरुषः सजातो अत्यरिष्यत पश्चात् भूमिमदोपुरः यत्पुरुषेण हविषाः देवायु बाहुराजन्यक्रतः ऊरु तदस्ति यद्वैस्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुषुराहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह तस्य देवा असन्वसे ईश्यते लक्ष्मीश्च पत्न्यो अहो अहं प्रपद्ये लक्ष्मीर्मीनस्य तां मामुणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोदबिल्वः तायाश्च बाह्या लक्ष्मीः उभयतुमां देवसखैर्यश्च मणिना प्रजा भूता मयि सम्भव कर्धमा प्रियं वासय मे कुले मातरं पद्ममालिं विनिर्यं पुरुषानहम् ॐ महादेव्यै च विद्महे लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी विश्वचर्षिणि सहुरिसः आवानस्मा स्मोदप्रतनासु देवी अवागतन्नववरेतो अस्मि तव कृत्वा तविषस्य प्रचेता त्वं कामन्यो